जय जय रघुवीरसमर्थ मोक्षानन्दनिधिं निलयं भ्रान्तिश्चिदं ज्ञानदं संसारार्णवतारकं मुनिनुतं वेदान्तवेद्यं विभुं भूमाख्येयमनन्तवीर्यमतुलं मोक्षेच्छुनाञ्जीवनम् वन्दे सद्गुरु श्रीधरं भवहरं सिद्धान्तरत्नाकरं धर्मोद्धारधुरीणमद्भुतमहो धर्मध्वजध्येयिनं ध्यानेनोद्धृतिशुद्धबुद्धितयं धर्मिष्ठगेयं गुरुं वेदान्ताम्बुधिमन्थनोद्भवसुधा वाङ्माधुरीधारिणम् वन्दे श्रीधरं भवहरं सिद्धान्तरत्नाकरं सद्बोधामृतवर्षणं सुखघनं कामेभपञ्चाननम् अज्ञानान्धतमोविदारणपटुं श्रेष्ठप्रभा भास्करं मायारण्यविनाशनद्यतमः प्रज्वालिदावानलम् वन्दे सद्गुरु श्रीधरं भवहरं सिद्धान्तरत्नाकरं सद्भक्तान्तरमोहसर्पगरुडं त्रैतापचन्द्रोदयं संसाराम्बुधिकुम्भजं शुभतमं भक्तेष्टकल्पद्रुमं प्रारब्धोद्यतमोक्षविघ्नघनभिद्वायुप्रचण्डं परम् वंदे सद्गुरु श्री धरम भवहरम सिद्धान्तरत्नाकरम् स्वद्यानस्थिति विश्वमेव मखिलम् जीवे शबंधादिकम् मत्वा दुखमतीवा सौंस्रुतिभ्यासौंगवा सुखिनम् यताह विश्वस्योधारणार्थमेव हिमुदा तद्ब्रह्मरूपादितम् वंदे सद्गुश्रीधर वैराग्यम ज्ञानवैराग्यमश्व भक्ति मुक्ति सुविता पाठेन स्त्र अवाप्नुयात जय जय रघुवीर समर्थ